नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। अर्जुन, गतदिने सर्वगः सर्वविद्भानुः विश्वक्सेनः जनार्दनः इति चत्वारि नामानि चर्चितानि। चार नाम चर्चा किए थे। सर्वगः, जो सब जगह जा सकता है वो सर्व, यह सर्वत्र गच्छति सः सर्वगः इति। यथा वयं तद्विषये सर्व शब्द से विषय किंचित चर्चितमासीत्। सर्व शब्द के ऊपर हम चर्चा किए थे। सर्वं नाम किमस्ति इत्यादि विषये। पुनः सर्ववित् इति विषये, सर्वं वेदितुं कः सर्वं ज्ञातुं शक्नोति, कौन सब कुछ जान सकता है, सर्ववित्। सर्वविद् भानुः इति नाम अस्ति खलु। तद्विषये कैमरा उदाहरणं स्वीकृतम् अथवा कंप्यूटर उदाहरणं स्वीकृतम्। यदि कंप्यूटर मध्ये केवलं कैमरा इति हार्डवेयर अस्ति चेत्, कंप्यूटर में केवल कैमरा हार्डवेयर है तो केवलं तत् फोटो कैप्चर कर्तुं शक्नोति, फोटो ले सकता है। तदेव सूक्ष्मदर्शकम् इति हार्डवेयर स्थापयामः चेत् उसी कंप्यूटर में सूक्ष्मदर्शक का हार्डवेयर डालेंगे तो तत्र सूक्ष्ममपि पश्यति। इत्युक्ते हम जितना हार्डवेयर डालेंगे उतना हम देख पाएंगे, यावत् स्थापयामः तावत् पश्यामः। यह सर्वः स एव सर्वं ज्ञातुं शक्नोति। जो सब कुछ है वही सब कुछ जान सकता है। जो कुछ है वो कुछ ही जान सकता है। वयं सर्वे भगवतः अंशाः स्मः, अतः अंशतः वयं जगत जानीमः। हम अंश से जगत को जानते हैं, या हमारे सामने विद्यमान, अस्माकं पुरतः विद्यमानं वस्तु अंशतः वयं जानीमः, संपूर्णतः ज्ञातुं न शक्नुमः। यदि मम पुरतः एकः लघु शिलाखंडः अस्ति चेदपि, एक छोटा सा पत्थर है तो भी हम उसी को एक ही एंगल से देख सकते हैं, पूर्णतया समग्रतया ज्ञातुं न शक्नुमः। किमर्थम? वयं हम सब कुछ नहीं है, इसीलिए सब कुछ नहीं जान सकते। किंतु भगवान सर्वः अस्ति, सः सर्वः, अतः एव सर्वज्ञः। वो सब कुछ है, अतः एव सर्वज्ञः। अहम यत् पश्यामि तत् सोपि पश्यति। मैं जो देख रहा हूँ वो वह भी देख रहा है। अन्ये अन्ये यत् पश्यन्ति तदपि सः पश्यति इति विषये चर्चितमासीत्। पुनः तत्र एकस्य शरीरस्य उदाहरणमपि दत्तं। किं रक्तं यत् करोति, रक्त, केवल रक्त सब कुछ नहीं कर सकता। केवलं रक्तं यदा एकं शरीरम् इति चिन्तयामः चेत्, शरीरे संपूर्णं शरीरं बहु कार्यं कर्तुं शक्नोति। यह पूरा शरीर, समग्रं शरीरं, सर्वं शरीरं सर्वविध कार्यं कर्तुं शक्नोति। किंतु केवलं रक्तम, एक शरीर के अंग कुछ ही कर सकता है, सब कुछ नहीं कर सकता है। एवं चर्चितमासीत्। अस्तु, अद्य वेदः इति विषये चर्चां कुर्मः। वेदः इति भगवतः नाम अस्ति। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः इति पादद्वयम्। अस्तु, वेदः इति विषये वयं दिननित्यजीवने किं जानीमः? वेदः इति बाल्यादारभ्य ये तत्र ब्राह्मणाः सन्ति, तेषां गृहे उपनयनसंस्कारं भवति, उपनयनसंस्कार होता है। तदनन्तरं वेदाध्ययनम् इति भवेत् इति वदन्ति। वेदाध्ययन होना चाहिए ऐसा बोलते हैं। एवम् एकं श्रूयते। पुनः तत्र त्रिवर्णानां कृते वेदस्य पठनमस्ति। वेद को पढ़ने के लिए तीन वर्णों के लोगों के लिए है इत्येवं श्रूयते। पुनः यदा पूजादिकं भवति, वेद मन्त्रम् इति श्रूयते। पुनः भारतीय ज्ञानस्य सर्वेपि किं वदन्ति, वेदमेव प्रमाणरूपेण स्वीकुर्वन्ति। बहुत लोग वेद को प्रमाण रूप से लेते हैं। सर्वमपि, ज्योतिषमपि वेदमूलमस्ति। ज्योतिष वेदमूल, आयुर्वेदं वेदमूलमस्ति, वेद से आया है। वेद, आयुर्वेदस्य मूलं वेदः अस्ति।
अस्माकं व्यवहारादिकं यद्यद् भवति तत्र वेदस्य अंशाः भवन्ति। यथा वयं नमस्कारं कुर्मः, भारतीयपरम्परा अस्ति, तत्तु वेदेन उपदिष्टं, तत्तु अनुसरामः। अथवा बहूनि आचरणानि वयं कुर्मः, तत्र वेदमूलमस्ति इति स्वीकुर्मः। वेदस्य अनुसरणं वयं कुर्मः। भारते सर्वत्र वेदं बहु प्राधान्यरूपेण स्वीकरोति, किन्तु केचन अग्रे अग्रे काले वेदस्य विरोधः अपि जातः इति सामान्यतया वेदः इति शब्दस्य एवं जानीमः। अत्र भवतां किमपि एवं वेदः इति विषये सामान्य परिचयः कथमस्ति? लोगों को सामान्य परिचय कैसा है? एवं अस्माकं अस्माकं कथं परिचयः अस्ति इति चेत् आरंभे मम एवम् आसीत्। आरंभ में मेरा ऐसा ही था। यथा उपनयन संस्कारः जातः तर्हि अध्ययनं कर्तव्यम्। अस्तु, अध्ययनं कृतं, तद्विषये न जानीमः। किन्तु तस्य गौरवं तु भारते सर्वत्र अस्ति। वेदवाक्यम्, इदं वेदवाक्यम् इति उच्यते चेत् यह वेदवाक्य है ऐसा कहते हैं तो एका आस्था भवति, आस्तिकता भवति तद्विषये। एक आस्था होता है, ये वेद वाक्य है ऐसा कहने से ओहो तत् असत्यमस्ति इति वक्तुं चिंतनीयं भवति। यह वेद वाक्य है ऐसा कहते हैं तो कोई असत्य है ऐसा बोलने के लिए चिंतन करेगा। एवं वक्तुं न शक्यते, वेदः उच्यते चेत् किमपि कारणं स्यात् इति चिन्तयन्ति। कोई कारण हो सकता है ऐसा चिंतन करते हैं। आधुनिक काले नास्ति वेदस्य किं प्रामाण्यं, वेद का क्या प्रामाण्यता लेना है, एवं चिन्तनानि सन्ति। अस्तु, अधुना वेदः इति शब्दस्य कः अर्थः इति कोशानुगुणं पश्यामः। कोश के अनुसार कोशः किं वदति इति पश्यामः। वेद इत्युक्ते संस्कृते व्युत्पत्तिः कथमस्ति? वेद वित् धातुः इति अस्ति तत्र। वित् धातुः इत्युक्ते ज्ञानम् इत्यर्थः। वेद शब्दस्य प्रयोगः कस्य कृते अस्ति? वित् इति अस्ति। विष्णुः इत्यपि तस्य अर्थं वदन्ति। वेदो नाम विष्णुः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः इति विष्णुसहस्रनाम स्तोत्रम्। वृत्तम् पुनः वृत्तम् इति मेदिनी। वृत्तम् इत्युक्ते केचन मंत्राः तत्र छन्दः इति वदन्ति। क्वचित् पुस्तके वित्तमित्यपि पाठः, कुछ पुस्तक में वित्त भी वेद कहा गया है। एवं यज्ञांगम इति एकत्र अस्ति। वेद को यज्ञांग कहते हैं, यज्ञांगम इति नानार्थ रत्नमाला। नानार्थ रत्नमाला कहता है वेद को यज्ञांगमाला। मीन शरीरावच्छेदेन भगवद्वाक्यम, ये भगवान के वेद नामक वेद, मीन शरीरावच्छेदन, मीन शरीर से युक्त होकर जो भगवान के वेद वाक्य हैं ये तत्व। तर्हि एवं तो न दृश्यते खलु, कोई वाक्य में मीन शरीर नहीं दिखता है ना। एतत् किमर्थम् एवम् उच्यते इति अध्ययनेन ज्ञातुं शक्नुमः। अध्ययन और बहुत सुनकर जाने। यथा मीनावतारं भवति खलु, मत्स्यावतारः, तद्विषये अत्र उच्यते। वन्दे इति वेदस्य विषये बहवः, श्रुतिः इति एकम् अस्ति। श्रुतिः इति शब्दः अस्ति वेदस्य नाम। यत्तु प्रकृतिमण्डले विद्यमान सत्यं यद् वर्तते, जो सत्य है उसका शब्द रूप ही वेद है। यत् सत्यम् अस्ति तस्य शब्द रूपमेव वेदः अस्ति इति। यथा किमपि वस्तु अस्ति तस्य नाम अपि भवति। कोई वस्तु है तो उसको उसका शब्द रूप और अर्थ रूप होता है। यथा अस्माकं सर्वेषां सविधे दूरवाणी अस्ति, हमारे सबके सामने फोन है, दूरवाणी अस्ति। तर्हि एतत् दूरवाणी इति अस्य शब्द रूपम, इसका शब्द रूप है। इसका अर्थ रूप जो सामने है वही अर्थ रूप है। तथैव जगति तत्र अर्थः एकमस्ति, कोई एक अर्थ है, सत्यमस्ति, तस्य शब्दरूपमेव वेदः इति वदन्ति। सः शब्दः तपस्विभ्यः दक्षिणकर्णेन श्रूयते इति अनुभविनः ज्येष्ठाः तत्र बोधयन्ति। तर्हि तदर्थमेव श्रुतिः इति अस्य नाम, जो सत्य प्रकृति मंडल में विद्यमान है
अथवा यत् सत्यमस्ति, सर्वत्र यत् सत्यमस्ति तस्य शब्दरूपः एव वेदः। तत्तु दक्षिणकर्णे, दक्षिण कान में सुनाई देता है, श्रूयते तपस्वी जनेभ्यः। ते तान मंत्रद्रष्टारः इति वदन्ति, उन लोगों को मंत्रद्रष्टार कहते हैं, इसीलिए उसको श्रुति, श्रूयते इति श्रुति, सुनाई देता है इसलिए श्रुति। एवं पुनः आचार्येण शिष्याय श्रूयते, आचार्य से शिष्य को सुनाई देता है। पुनः तदपि कथम, यथा सत्यमस्ति तथैव यथावत् भाव हो तस्य, तत्र यदा भावः वाक्येषु सम्यक् प्रकटितं भवति, वाक्य के वेरिएशन में भाव अच्छे से होता है, तर्हि स्वरानुगुणं तत्र छन्दोयुक्तः वेदः भवति इति अस्ति। तर्हि त्रयी इत्यपि एकं नाम अस्ति वेदस्य, वेद को त्रयी भी कहते हैं। त्रयी नाम ऋग्वेद, यजुर्वेद, सामवेदाख्यम वेदः इति, त्रयी तीन वेद को मिलाकर त्रयी कहते हैं। अथर्ववेदः अपि अत्रैव अंतर्भवति इति स्वीकर्तव्यम्। अथर्ववेद को ये त्रयी में, वेद त्रयी में ही अंतर्भूत है, ऐसा स्वीकार कर सकते हैं। वे त्रयी इत्यपि वदन्ति, आम्नाय इति वदन्ति, श्रुति निगमा इत्यपि अत्र वदन्ति। अस्तु, कोशे एवमस्ति। तत्र विद् धातु, विद्यते इति वयं शब्दस्य प्रयोगं कुर्मः। विद्यते मतलब ज्ञायते, विद्या इति शब्दस्य प्रयोगं कुर्मः। विद्या, विद्या नाम ज्ञानम। यद विद्यते सा विद्या, जो विद्यमान है उसी को विद्या कहते हैं। यद विद्या, या विद्या, यद विद्यते सा विद्या, जो है वही विद्या है। तर्हि वित् धातुः सत्यं, विद्यते इत्युक्ते ज्ञानम् इति वित् धातोः प्रयोगः अन्य अन्य पदेषु अस्ति। एवं स्मरन्ति वा किमपि? विद्यते, विद्या, पुनः एतादृशशब्दाः वित् धातु सहित, वित् धातु सहित, वेदः, विद्यते, विद्या, एवं शब्दाः सन्ति। यथा एवं वदामः, ब्रह्मवित् इति वदामः चेत् ब्रह्मज्ञानी इति अर्थः भवति। वेदवित् इति वदामः चेत् वेदज्ञानी, शास्त्रवित् इति वदामः चेत् शास्त्रज्ञानी। अथवा एवं वित् इति शब्दस्य एवं प्रयोगः अस्ति, ज्ञानम् इति। यः यत् सत्यं तदेव वेदः। एतत् वेदवाक्यमस्ति इति कश्चन किमपि दर्शयति, किसी भी वाक्य को यह वेदवाक्य है आप मान लीजिए, एतत् वेदवाक्यमस्ति इति मिथ्यामेव दर्शयति चेत् सः वेदः न भवति, वो वेद नहीं बनता है। यत् सत्यं स एव वेदः, तस्यैव कृते वेदशब्दस्य प्रयोगः कृतः। ते वेदाः चत्वारः इति वदन्ति। तर्हि तत्र वेदः एव विष्णुः इति अत्र उच्यमानमस्ति। वेद विष्णु का सहस्रनाम में एक नाम है, एक नाम अस्ति वेदः इति। तर्हि वेदो नाम, तत्र एकं वदन्ति खलु, वेद शिव शिवो वेदः, वेदाध्यायी सदाशिवः इति वदन्ति। शिव नाम भी विष्णु का है, सर्वः शर्वः शिवस्थाणुः इति अत्र आगच्छति आरंभे, सर्वः शर्वः शिवः इति। शिव नाम भी विष्णु का ही है। तर्हि वेदः शिवः, वेद ही शिव है, शिवो वेदः, शिव ही वेद है, वेदाध्यायी सदाशिवः, वेदाध्ययन करने वाला सदाशिव है। एवं तत्र वाक्यानि शास्त्रादि विषयाः तत्र सन्ति। एतस्य अर्थं कथं ज्ञातव्यं, मन में धारणा होना। न श्रूयते महोदय, वो आवाज नहीं आ रही है। न श्रूयते वा? आम्, इदानीं हाँ। श्रूयते। अस्तु, अधुना भगवद्गीतायाम् अस्ति, स्थिरबुद्धिर्सम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः।
स्थिर बुद्धि, जो स्थिर बुद्धि है, स्थिर बुद्धि, असम्मूढ़ो, जो मूढ़ नहीं है, ब्रह्मवित् ब्रह्मणि स्थितः इति। अस्तु भवतु, किन्तु मम प्रश्नः अस्ति, मेरे प्रश्न है, अधुना वेदः इत्युक्ते भगवान् इति भवन्तः वदन्ति, आप लोग बोलते हैं भगवान, भगवन्तं दृष्ट्वा एतावान् संतोषः भवति, इतना आनंद होता है, भगवन्तं दृष्ट्वा सर्वेपि संशयाः नश्यन्ति, भगवन्तं दृष्ट्वा सर्वविध कामनाः नश्यन्ति, भगवान को देखकर सभी प्रकार के मोह नष्ट हो जाते हैं, केवलं भगवत प्रीति ही भवति, तं दृष्ट्वा तद्विषये अनुरागः भवति, भगवान के ऊपर अनुराग होता है, भगवन्तं दृष्ट्वा ततः निवर्तयितुं मनः न भवति, उसको देखकर देखते ही रहने का मन होता है, उससे निकलते नहीं है, एवं भगवतः विषये अनुभविनः वर्णनं कुर्वन्ति, ऐसे भगवान के विषय में वर्णन करते हैं। तर्हि अत्र उक्तं वेदः शिवः इति, अथवा विष्णुः वेदः इति, वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः इति। तर्हि तत्र के आधुनिककाले वयं कलियुगे पश्यामः, ब्राह्मणाः वेदं पठन्ति, वेद पढ़ते हैं, वेदाध्ययनं कुर्वन्ति, तत् श्रुत्वा, उसको सुनकर क्यों ऐसा मन नहीं होता, अयो कब समाप्त होगा, कदा समाप्यते इदं तो मंत्रं गच्छति इति मनः किमर्थं दर्शयन्ति? भगवान् अस्ति खलु, दृश्यते चेत् तथा भवितव्यम् इति केचन प्रश्नं, तत्र केचन प्रश्नाः भवितुम् अर्हन्ति। पुनः एतदेव भगवान् अस्ति खलु, वेद ही भगवान् है, तो एतत् वदन्ति, एतत् कार्यम्, एषः एतत् जपं करोतु, एतत् ध्यानं करोतु, एतादृश हवनं करोतु इत्यादि वदन्ति, कः परिणामः भवति, क्या परिणाम होता है? एवं एवं समाजे अस्ति तद्विषये, एतत्तु प्रत्यक्षतः वयं पश्यामः। तत्र वेदस्य अध्ययनं यः करोति, तस्य तु किं तत्र जीवनं तस्य तदेव अस्ति, तस्य उदरपोषणार्थं सः तत् करोति, उदरपोषण के लिए वो वह कर रहा है, एवं स्थितिः दृश्यते। केवलं सः वेदं पठति, मन्त्रं वदति, पूजां कारयति, तर्हि वेदः भगवान् अस्ति चेत् वेदस्य एवं किमर्थं प्रभावः भवति, वेदं श्रुत्वा किमर्थं तद्विषये आकर्षणं न भवति सर्वेषाम् इत्यादि मनसि आगन्तुं शक्यते खलु। तर्हि तद्विषये अधुना उच्यते यत् वेदः यथा, तत्र वेदस्य कथने ये नियमाः सन्ति, वेदस्य कथने यत् भावः यः मनसि भवेत्, तत्तु प्रायशः कोऽपि न पालयति इति स्पष्टतया ज्ञायते। यथा वेदपठनकाले तत्र स्थिररूपेण उपवेष्टव्यम् इत्यादि तत्र वदन्ति, अस्माकं सामर्थ्यं नष्टमस्ति, एकं वेदं वेदवत्, वेद को वेद जैसे ही कहने का सामर्थ्य हमारा नष्ट हो गया, एकं सामर्थ्यं वय अस्माकं नष्टम् इत्येकम् एकः विषयः अस्ति। पुनः तत्र वेदः अनन्तः इत्यपि वदन्ति, वेद अनन्तः, तस्य सीमा नास्ति, एतावदस्ति इति, अनन्ता वै वेदाः इति वदन्ति, अनन्तः। पुनः सर्वं वेदमयम् इति, सब कुछ वेदमय है। अधुना यद् अहं वदामि तत् यः यः शब्दः अस्ति, जो शब्द है, सब कुछ वेद के, वेदस्य मूलम् अस्ति तस्य इति वदन्ति। तर्हि शब्दः इति वेदमूलं गायत्री मंत्रम् इति वदन्ति, वेद के मूल गायत्री मंत्र, सवित्र देवता इति वदन्ति। सवित्र देवता इत्युक्ते सूर्यनारायणः, सवित्र सूर्यनारायणः, जो सूर्य नारायण है, सूर्यः इत्युक्ते केवलम् एतावत् नास्ति, यः सर्वत्र सर्वविद् भानुः अस्ति, जो सब कुछ जानने वाला सूर्य है, वह सवित्र नारायणः। तत्र वेदस्य मूलं, तत्र तन्मन्त्रं वेदमूलं, तस्य मूलं प्रणवः इति, उसके मूल है प्रणव है, प्रणवः इति ओंकारः इति अस्ति, तेनैव इदं जगद्वर्तते इति।
एवं तत्र वेदस्य विषये वदन्ति शब्दात्मक सम्पत् अस्ति इति। प्रणवे वदन्ति अकारः विष्णुरुद्दिष्टः उकारस्तु महेश्वरः मकारः ब्रह्मा इति। एवं तत्र मकार को ब्रह्मा विष्णु महेश्वरः इति अकारादि तत्र एवं तत्र वेदस्य विषये वदन्ति। तथापि मम तो श्रांति ही एवं भवति वेद के विषय में समझने के लिए। हम तो श्रांति ही हो सकते हैं, क्योंकि यथा ज्ञानी कश्चन वदति चेत तद भिन्नम भवति। ज्ञानी कुछ बोलता है तो उसके बारे में वो अलग होता है। अहम तो अज्ञानी अस्मि, किमपि यथाशक्ति वदामि। सम्यक रूपेण ज्ञातव्यं चेत तदेव ज्ञानिभिः एव प्रष्टव्यं। ज्ञानी लोगों से ही कर सकते हैं हम वेद के बारे में। वेदस्य विषये भवतां किमपि वक्तव्यमस्ति चेत् वदन्तु। भगवान् वेदः इति यद् यथा यथा सुन्दरं वचनं भवतु, एकं मधुरं वचनं वदामः चेत् सः परिणामं ददाति, हृदय में कोई बदलाव लाता है। वचन का उतना ताकत होता है ना, वचनस्य तावत् ताकत बलं भवति। यदि क्रोधेन वचनं वदामः चेत् तदपि हृदये परिवर्तनम् आयाति। यथा हृदयं किम् अस्ति, किमपि स्थूल वस्तु अस्ति, कोई स्थूल वस्तु है, रक्त मांसादिभिः निर्मितमस्ति। वचनं किम् अस्ति, केचन तरंगाः सन्ति, कोई तरंग है, वायु तरंगः भवति, सः तरंगः कर्णे पतति चेत् हृदये तत्र स्थूल शरीरे तत्र परिवर्तनानि आयान्ति। इत्युक्ते एकस्य वचनस्य शब्दस्य कियत् बलमस्ति इति वयं जानीमः। कितना बल है ये तो हम जानते हैं। यथा बाल्यादारभ्य अस्माकं जीवनपर्यन्तं वयं पश्यामः, वचनस्य एकं वचनं, एकं दुष्टं वचनमस्ति चेत् हृदये कथं परिणामं ददाति, एकं सद्वचनमस्ति चेत् हृदये कथं परिणामं ददाति, एक प्रीतियुक्तवचनमस्ति चेत् हृदये कथं परिणामं ददाति इति वयं सर्वे जानीमः। इत्युक्ते वचनस्य बहु, शब्दस्य बहु ताकत् तत्र सामर्थ्यं भवति। शब्दः बहु किमपि परिवर्तयति, शब्द बहुत कुछ परिवर्तन करता है। शब्देन बहवः कार्याः भवन्ति, शब्द से ही बहुत सारे कार्य होता है। शब्दमयो वेदः इत्युक्ते शब्द, ऐसा ही शब्द वेद में है। वेदेषु एतादृशैव शब्दाः सन्ति, किन्तु संस्कृते अस्ति वेदः। वेद तो संस्कृत में है, कन्नड़ भाषायां नास्ति वा, हिंदी भाषायां नास्ति वा, अन्य भाषासु नास्ति वा इत्यादि प्रश्नादिकं भवति। वेदः तो ज्ञानमस्ति, वेद मतलब ज्ञान है, तर्हि किमर्थं संस्कृते एव विद्यमानं ज्ञानम् इति वदन्ति। संस्कृत में ही है तो ये ज्ञान है, ऐसा क्यों कहते हैं। किम हिंदी भाषायाम् अस्ति चेत् तत् वेदः नास्ति वा। अहं करोमि, तस्य अनुवादं करोमि, मैं उसका अनुवाद करता हूँ यथा वेदः वदति। सत्यं वद धर्मं चर इति तत्र वेदः, वेदवाक्यम् अस्ति। सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः इत्येवं वेदवाक्यानि आयान्ति। तदेव अहं हिंदी भाषायाम् अनुवादं करोमि, अथवा अन्य भाषासु अनुवादं करोमि। सत्य बोलो, सत्य हेळु, सत्य बोलिए, बोलो, धर्म आचरण करो, एवं उच्यते। तर्हि एतद् वेदः नास्ति, तदेव वेदः इति किमर्थं? वही वेद है, ऐसा क्यों इति अस्ति चेत् तत्र संस्कृत इति भाषा विषये सम्यक् एकं ज्ञातव्यं। पुनः यदा अस्माकं भावः, जो भाव हृदय में उत्पन्न होता है, उसका शुद्ध प्रतिक्रिया एक अच्छी भाषा में ही हो सकता है। यथा भावः यः हृदये भवति, सः यथावत् जो जैसा है वैसे ही प्रकट होने के लिए, यथा मम भावः एवम् अस्ति, अहम एवं वचनं वदामि, ऐसे वचन को मैं बोलूंगा, तद वचनम मम भावम यथावत, जो जैसा भाव है वैसे ही ले जाने का सामर्थ्य
जो भाषा रखता है उसी को संस्कृत कहते हैं। या भाषा अधुना मम हृदये भावः अस्ति, उम, किमपि तत् यथावत् जो जैसा है वैसे ही प्रकट करने का। यदि अहं चत्वारि वर्षाणि अथवा 5-6 वर्षाणि संस्कृताध्ययनं कृत्वा, संस्कृत के अध्ययन करके मैं संस्कृत में बोल सकता हूँ, एतदेव संस्कृतं नास्ति। संस्कृतं नाम शुद्धं संस्कृतं नाम किमस्ति, यत् यत् भावः अस्ति, जो अंदर भाव है वो वैसे ही प्रकट जब होता है। यदि भावः यथा अस्ति तथैव यदा प्रकटं भवति, तत्र वेरिएशन भावे यदि एवं उच्यते चेत, हाँ भवान सत्यम वदति, इस वाक्य को हम हजारों तरीके से बोल सकते हैं। हाँ, भवान तो सत्यम वदति, एवं वदामि चेत तस्य अर्थः भिन्नः भवति। भवान सत्यम वदति, तुम सत्य बोलते हो, एवं तस्य अर्थः भवान सत्यं वदति, एवं वदामि चेत् तस्य अर्थः भिन्नः भवति। तस्य एक यस्य शब्दस्य उपरि वयं बलं दद्मः तदनुगुणम् अर्थादिकं तत्र भवति। यथा भावः तथैव प्रतिक्रिया यदि भवति तर्हि सः वेदः इति अत्र उच्यते। तदेव संस्कृतम् इत्युक्ते परिष्कृतं, परिष्कृत है, उसमें कोई दोष नहीं है, दोषः नास्ति, संस्कारः तत्र अस्ति, संस्कृतम् अस्ति इति कारणात्। अधुना वयं वेदाध्ययनं तत्र कुर्वन्ति, तत्र जनाः कुर्वन्ति वेदाध्ययनं। तत्र अहं कृष्णयजुर्वेदम् अध्ययनं करोमि, शुक्लयजुर्वेदं करोमि, अथवा एवं करोमि इति। किन्तु तस्य बहवः नियमाः भवन्ति। वेदं बहु स्ट्रैट् उपविश्य एवं पठनीयं भवति। पुनः तत्र अस्माकं मूलबन्धं कृत्वा वक्तव्यं भवति, मूलबन्ध करके बोलना है। कुछ कुछ बहवः नियमाः भवन्ति, गुरुभिः ज्ञातव्यं भवति, गुरु लोगों से ही जान सकते हैं। एवं नियमाः सन्ति इति अस्ति, तादृशं किमपि नास्ति इति कारणतः तस्य प्रभावोऽपि न दृश्यते। पुनः वेदस्य प्रत्येकस्मिन् वाक्यान्ते, प्रति वाक्यांत में थोड़ा सा गैप होना चाहिए, किंचित अंतरम भवति। पुनः सर्वेपि अक्षराणि स्पष्टतया उच्चारिताः भवन्ति, सारे अक्षर स्पष्ट रूप से उच्चारण होना चाहिए। पुनः प्रत्येकस्य स्वरः सम्यक् भवति, यत् स्वरेण गुरुः उक्तवान्, यथा रेकॉर्डिंग भवति खलु, जैसे रेकॉर्डिंग तत्र अहं यद् वदामि तत् तथैव अग्रे गन्तव्यम् इति भवति। तदर्थम् अधुना किमपि उपनिषद्वाक्यं भवति, कोई उपनिषद्वाक्य, अधुना उदाहरणार्थम् अहम् अवदम्, सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः इत्येवं वाक्यमस्ति, उपनिषद्वाक्यम्। एतद्वाक्यं किं वक्तुम् आरब्धवान्, विस्मृतवान्। किं वदामि स्म, क्या बोल रहा था? एतत् किमर्थम् अवदम्? एवं यथा वदति एवं किं मूलबन्ध कृत्वा नियमाधिकं तत्र भवति इति अस्ति। अस्तु, भवितव्यं खलु। यदा अहं वदामि अंततः अस्ति, मम अंततः बहु क्लेशाः सन्ति, अंदर में बहुत क्लेश है, बाहर से बोल रहा हूँ सत्यं वद धर्मं चर, एवं चेदपि तत्र परिणामः न भवति। यत् एतत् अन्ततः तस्य आगच्छति चेत् अवश्यं परिणामः भवति इति एकम् अस्ति। पुनः वेदः नाम सर्वं मिलित्वा अस्ति, वेदः नाम केवलम् एवं श्रूयमाणः शब्दः इति नास्ति। वेदः नाम भावः, शब्दः, मात्रा, छन्दः, तस्य सर्वमस्ति, ज्ञानम् इति सर्वं मिलित्वा तत्र सर्वः इति अस्ति खलु, समग्र वेदः तथा भवति। वयं किं चिन्तयामः, वेदः नाम एषः वेदः, वेदमन्त्रपुस्तकं दर्शयित्वा वदामः ये वेद है, किन्तु सः कथं वेदः भवति? पुस्तक तो तत्र अक्षरमस्ति, तत्तु अहं पठामि, त्वं पठितुं शक्नोति, सर्वेपि पठितुं शक्नुवन्ति, सब लोग पढ़ सकते हैं। अहं वेदं पठितवान्, मैं वेद पढ़ लिया, तर्हि वेदं पठितं वा अन्यत् पठितं वा?
वेदः नाम कः इति ज्ञातव्यं खलु आदौ। वेदो नाम एवं वचनम् इति अस्ति। तर्हि एतदेव सत्यं वद धर्मं चर, एतदेव वेगेन वदामि, सत्यं वद धर्मं चर स्वाध्यायं न प्रवदः, एवं वदामि चेत् वेदः नास्ति। वेदस्य गतिः, तस्य भावः हृदयात् भवितव्यं, पुनः तस्य कम्पनं यदस्ति अस्माकं सत्यं पुनः स्वाध्याय प्रवचनाभ्याम न प्रमदितव्यम, स्वाध्याय और प्रवचनों में प्रमाद नहीं करना है, प्रमादम न कर्तव्यम इति। स्वयं अध्ययनं कर्तव्यं निरन्तरं, पुनः प्रवचनादिषु न प्रमदितव्यं, प्रमाद नहीं करना है। आचार्य एवं तत्र वेदवचनम् एवम् आयाति। तर्हि तत्सर्वं वयं वेगेन वदामः चेत् न भवति सम्यक्। वेग से बोलेंगे तो उसका अर्थ नहीं होगा। तदेव भावः तत्र प्रधानः, पुनः तस्य तदेव व्यङ्ग्येन वदामः खलु वयं किमपि वचनं वक्तव्यम्। ओ तुम तो बहुत सत्यवान हो, एवम् उच्यते चेत् एतस्य अर्थः कः भवति? त्वं तु बहु सम्यक् मिथ्या वदति इति अर्थः अपि भवति। वचनं किमस्ति? तुम तो बहुत सत्यवान हो, एवं वचनमस्ति। भावः किं भवति? तुम तो बहुत अच्छे से मिथ्या बोल लेते हो, एवं भावः प्रकटः भवति। इत्युक्ते उस वेरिएशन में अर्थ होता है। स एव शब्दः भिन्न छंदसा उच्यते चेत, वही शब्द अन्य छंदस में कहा गया तो अन्य अर्थ होते हैं। तर्हि वेदः नाम कः? एवमस्ति, एतादृशं सत्यवचनं भावपूर्णं यः भावः सः प्रकटीकर्तुं तत्र अलङ्कारयुक्तं छन्दोयुक्तम् अलङ्कारयुक्त, अलग अलग अलङ्कार उपमा अलङ्कार आदि अलङ्कार युक्त छन्दोयुक्त एक सत्य को बताने वाले भाव को भावः तदेव वेदः। सत्य कथन शब्दः स एव वेदः इति उच्यते। तादृशं भाववाहत्वं वाहकत्वं संस्कृत भाषायाम् अस्ति। सत्य भाव को बाहर निकलवाने का जो भाव है वो संस्कृत भाषा में है। संस्कृत भाषायां तादृश सामर्थ्यम् अस्ति, उतना सामर्थ्य है। अतः वेदः अथवा यथा अम्बा इति शब्दं वयं वदामः, माता अम्मा इत्यादि अस्ति खलु, सर्वत्र किमर्थं कॉमन अस्ति? तत्तु स्वाभाविकतया आगच्छति इति, स्वाभाविक रूप से आता है एवं अस्ति। तर्हि तथैव बहवः शब्दाः भवन्ति स्वाभाविक रूपेण, स्वाभाविक रूप से होते हैं। तादृशं तादृशी भाषा इति वेदस्य विषये उच्यते। तर्हि वेदाः अनन्ताः, वेदस्य आदि अन्त्यं नास्ति। तर्हि केचन वदन्ति खलु वेद को नष्ट नहीं होना है, वेद को बचाने के लिए हम ये कर रहे हैं, वेदं रक्षयितुं। वेदः यदि भगवान् अस्ति, भगवान् को तुम बचाएगा, भगवन्तं त्वं रक्षति वा इति प्रश्नाः भवितुमर्हति। तर्हि वेदः नाम तत्र समग्रं तस्य स्वरूपमस्ति। सः तस्य आदि अन्त्यम् इति नास्ति, अनन्तमस्ति। किन्तु तस्य ग्रहणं वयं कियत् कर्तुं शक्नुमः? वेद के एक अंश है, वेद के जो मंत्र के यदा लिखित पुस्तकेषु यदस्ति वेदस्य एकः अंशः। कश्चन ब्राह्मणः तत् वेदं पठति, कोई ब्राह्मण उस वेद को पुस्तक देखकर या पढ़ रहा है या गुरु के द्वारा सुनकर कंठस्थ करके बोल रहा है, तो सः शब्दः वेदस्य एकः अंशः। हमें वेद का कोई एक अंश ही प्रकट हो रहा है, एकः अंशः एव प्रकटः भवति। अतः एव अस्माकं एक अंशतः परिणामाः भवन्ति, अंशतः ही परिणाम होते हैं। यदि वेदः समग्रतया सर्वतः परिणामं प्रकटः भवति, सद्ब्राह्मणः अस्ति, सम्यक् तस्य सामर्थ्यम् अनुष्ठानादिकमस्ति, तस्य सत्याचरणमस्ति, दुष्ट आचरणं नास्ति, सः सन्मार्गे अस्ति चेदेव सः वेदः। पुनः यद्यत्
परंपरागतम अस्ति तत्सर्वम संरक्षितम अस्ति। जो परंपरागत है वो सब संरक्षित है, तभी वो वेद वैसा प्रकट हो सकता है। तथैव समग्र वेदस्य श्रवणम भवति। वयम तो अंशतः शृणुमः, अंशतः सुनते हैं, इसीलिए वैसे भाव भी नहीं होता है। वेदो नाम विष्णु इति भावः नायते। अस्तु, एवं वेदः इति विषये चर्चितम्। ध्वनि न आयाति। न श्रूयते भ्राता। श्रूयते वा ध्वनिः? आम्, इदानीं। हाँ, अधुना कोऽपि दूरवाणी आगता, कोई कॉल आ गया था, अनिवार्य हा, रूपेण स्वीकर्तव्यमासीत्। हा। अस्तु, तर्हि तथैव वेद वेद इति शब्दस्य अर्थं तु वयं न जानीमः, किन्तु अस्माकं गौरवम् अस्ति तद्विषये। हमारा गौरव है, अस्माकं रक्ते अस्ति तद् गौरवं, हमारे रक्त में है, हमारे वंश में तथा आगतम् अस्ति। भारतदेशे तथा अस्ति सर्वेषां, सर्वेषु संप्रदायेषु, कोई भी संप्रदाय हो, यथा रामानुज संप्रदायः भवतु, मध्व, शङ्कर अथवा यः कोऽपि संप्रदायः भवतु, वेदस्य विषये बहु गौरवम् अस्ति। वेदस्य पठनविषये बहवः मतभेदाः सन्ति। वेद के पढ़ने के नियमों के विषय में बहुत सारे मतभेद दिखाई देते हैं। बहवः बहुविधतया तत्र चिन्तयन्ति। अ, अ, पुनः यद्यत् शास्त्रे उक्तं तत्सर्वम् अप्लै कर्तुं सामर्थ्यम अस्माकं नास्ति। जो शास्त्र में कहा गया वो अप्लाई करके हम वेद पढ़े, ऐसा सामर्थ्य हम खो दिए हैं। तादृशं सामर्थ्यं वयं नाशं कृतवन्तः। तर्हि कथं परिणामः आयाति वेदस्य इति अपि एकः प्रश्नः अस्ति। तर्हि आप प्रभाव नहीं दिखाते हैं, केवल बोलते रहते हैं, आप दिखाइए प्रभाव एवं उच्यते चेत् किम् अस्माकं सामर्थ्यं नास्ति, किन्तु अस्माकं रक्ते तद्विषये गौरवः अस्ति, उस विषय में गौरव है। उसके एक अंश को पढ़ने का सौभाग्य है, तस्य एकम् अंशं पठितुं सौभाग्यमस्ति, तस्य एकम् अंशं श्रोतुं ज्ञातुं सौभाग्यमस्ति। पुनः तदर्थमेव महाभारतादि ग्रन्थाः किमर्थम् आगताः? व्यास व्यासः जानाति जनाः सामर्थ्यं न नष्टं कुर्वन्ति, ये लोग अपने सामर्थ्य को नष्ट कर लेते हैं, इसीलिए महाभारत आदि पुण्य ग्रंथान, अष्टादश पुराणानि सर्वेभ्यः, सभी के लिए तत्र वेद वेदार्थमेव तत्र बोधयन्ति। वो सामर्थ्य नष्ट हो जाता है। सोपि वेदः एव अस्ति, वेदवदेव पवित्रमस्ति, वेदवदेव सत्यमस्ति, सोपि वेदः एव अस्ति, किन्तु वेदमन्त्ररूपेण न भवति। तत्र पुराणं, श्रुति स्मृति पुराण इतिहास इति चत्वारि भवन्ति। श्रुति नाम वेदः, स्मृति नाम यत् श्रुतं सब तत् स्मृतं, जो सुनाई देता है उसको स्मरण करके जो कहते हैं, जो सुनाई देता है वो वैसे ही कहना श्रुति है। यत् श्रुतं तत् स्मृत्वा कथनम स्मृति ही, जो सुनाई दिया सत्य उसको स्मरण कर करके कहना वो स्मृति है। पुराणम नाम यत् पुरा अपि नवम, जो विविध कथा आख्यान आदि द्वारा सरलतया तत्र भाव भाव को देने वाले जो कथाएं हैं, साहित्यानि ये सन्ति ते पुराणानि इति। पुनः इतिहासं एवं आसीत्, इतिहा आसा, एवं आसीत्, ऐसा ही हुआ था, एवं इतिहास इति चत्वारि वदन्ति। तर्हि सर्वस्य मूलं किमस्ति? वेदः इति। तर्हि वेदस्य मूलं किमस्ति? सावित्री मन्त्रं, गायत्री मन्त्रम् इति। तस्य मूलं किमस्ति? प्रणवः। तस्य मूलं किमस्ति? प्रणवः एव भगवान् विष्णुः इति।
उच्यते शब्दरूपः विष्णुः इति तत्र वदन्ति। तर्हि वेदः अग्रे वेदवित्, यः वेदं जानाति सोऽपि स एव जानाति। वयं तो कथं जानीमः वेदम्? अहं 10 वर्षाणि अध्ययनं करोमि तर्हि वेदवित् न भवामि, 20 वर्षाणि अध्ययनं करोमि तथापि अध्ययनार्थम् अवशिष्टं भवति, 10 जन्म स्वीकृत्य अध्ययनं करोमि तथापि अवशिष्टं भवति। 10 जन्म लेकर मैं वेदाध्ययन करता हूँ तो वेदाध्ययनं समग्रतया न भवति। तर्हि वेदवित् इति कः अस्ति? यह एकमपि वाक्यं समग्र रूपेण जानाति, वेद के एक वाक्य को समग्र रूप से जानता है। गत दिने नमक की उदाहरण हम लिए थे। नमक मतलब किं लवणस्य उदाहरणम् अस्माभिः स्वीकृतम्। बालकाः जानन्ति लवणम्, ओ लवणं सर्वे जानन्ति वा इति पृच्छन्तु विद्यालयं गत्वा। कोई किसी स्कूल में जाकर सबको पूछिए, आपको आपको लवण क्या है पता है क्या? लवणं किमस्ति जानन्ति वा? सर्वे जानन्ति, हाँ अहं जानामि सर्वेपि जानामि इति वदन्ति। सर्वेभ्यः लवणं प्रयच्छन्तु, पाके भोजन में अलग अलग भोजन में उस नमक को डालने के लिए कहिए। हाँ, यह सम्यक रूपेण स्थापयति स एव सम्यक जानाति। उस लवण को सही प्रमाण में जो डालता है, उस लवण को जो सही उपयोग करता है, वही तो लवण के बारे में जानता है। केवल यह लवण है, एतत् लवणमस्ति इति कथनेन लवणं ज्ञातम् इति अर्थः नास्ति खलु। यह लवण है, इतना कहने से वो लवण है ऐसा अर्थ नहीं होता। यदि तस्य प्रयोगः सम्यक् करोति, लवणः कुतः आगतः, कहाँ से आया है, इसका मूल क्या है, एतत् कुत्र गच्छति, एतत् कुतः आगतम्, एतत् उदरे गच्छति चेत् किं परिणामं करोति, तस्य परिणामस्य परिणामः किं भवति, तद् तेन किं भवति इत्यादि सर्वं यः जानाति स एव लवणं जानाति, वही लवण को जानता है। एवं वयं कस्य विषये जानीमः? वेदस्य एकं मन्त्रमपि, एकं शब्दमपि वयं न जानीमः। एक शब्द को भी हम समग्र रूप से नहीं जान सकते। केवलं वक्तुं शक्यते, हाँ ये वेद है, ये तो नमक है, ऐसा केवल कह सकते हैं। किंतु तस्य प्रयोगः, तस्य सामर्थ्यं, तस्य लाभः, तस्य बलम् इत्यादि वयं ज्ञातुं न शक्नुमः। तदर्थं कोऽपि वेदवित् विष्णु एव कर्तुं शक्नोति। जो वेदवित् होता है वह विष्णु है, जो विष्णु है वही वेदवित् है। तं विहाय अन्यः वेदविद् भवितुं वेदविद् नास्ति। भगवन्तं विहाय अन्यः वेदविन् नास्ति। वेदवित् साक्षात् भगवान् अस्ति। जो वेदवित् है वो साक्षात् भगवान है। एवं तदर्थमेव भारते यः वेदं पठति तद् तस्य विषये गौरवम्। इत्युक्ते वेदस्य गौरवमस्ति, तस्य व्यक्तेः नास्ति। अधुना कश्चन व्यक्तिः किमपि, अस्माकं दौर्भाग्यमस्ति, दुराचरणं करोति, वेदमपि पठति, दुराचरण करता है, वेद भी पढ़ता है, वयं तमपि गौरवं दद्मः, उनको भी गौरव देते हैं। एतत् तो अस्माकं दौर्भाग्यमस्ति। तथापि वेदस्य तथा गौरवभावः अस्ति खलु, सः रक्षणीयः, वो भाव को रक्षण करना। किन्तु अस्माकं दौर्भाग्यमस्ति, यः वेदं पठति सः वेदस्य अंशम् अध्ययनं कर्तुं प्रवर्तते। सर्वेपि एवं सदाचरणयुक्ताः इति न भवन्ति। केचन धनार्थं पठन्ति, केचन केवलं पीडया पठन्ति, ज्येष्ठानां पीडया पठन्ति। एवं भवति चेदपि वेदस्य विषये जनाः गौरवं किमर्थं कुर्वन्ति? सः भावः अस्ति, सह तो रक्षणीयः। वेद के विषय में जो गौरव है वो तो रक्षा करना है। यदि कश्चन पठन् अस्ति तथापि वेदस्य विषये गौरवः अस्ति इति गौरवं दातव्यं, तद्विषये अपि गौरवः भवितव्यम् इति भावः। तदा एव भगवतः विषये ज्ञातुं शक्यते खलु। वेदः इति विष्णोः कतमः नाम, कितने 127 का 27वां नाम। वेदः, वेदवित् इति विषये अपि चर्चितं, वेदवित् के बारे में भी चर्चा की है। अव्यङ्गः वेदाङ्गः इति विषये अग्रे चर्चां श्वः कुर्मः। अस्तु वा, समापयामि वा? दोषाः भवन्ति मम वचने, तथा तो पवित्रं न भवति।
क्लेशाः दोषाः भवितुमर्हन्ति। चिंतनम भवतु इति धिया चर्चा। चिंतन होना चाहिए, इसीलिए हम बात कर रहे हैं। हम तो श्रान्तः एव भवामि। इसको समझते हुए यथा गुरु कृपया एव अवगन्तुं शक्यते। जो समझना है गुरु कृपा से समझ सकते हैं अच्छे तरीके से। अस्तु, अत्र समापयामः वा? कथं भवन्तः तु श्रवणं बहु कुर्वन्ति मम। अहं कथनं करोमि ज्ञानं विना, तथापि भवन्तः शृण्वन्ति। कुछ भी ज्ञान के बिना मैं बोलता रहता हूँ, आप लोग सुनते रहते हैं। ये आपकी अच्छे गुण है। भवतां गुणमस्ति। अस्तु अस्तु, अत्र किमपि वक्तव्यमस्ति वा भवतां? एकम् अत्र अस्ति प्रजक्ता भगिनी। प्रजक्ता भगिनी, नीलम महोदयः, आप तो बहुत देर से सुन रहे हैं। बहु समयात् शृण्वन्तः सन्ति। किमपि वचनं वदन्तु, स्वपरिचयं प्रयच्छन्तु, खुद की परिचय दीजिए। न वदन्ति वा? कृपया कथयन्तु। अस्तु, भवतु संदेशं प्रेषयितुं शक्नुवन्ति। जो भी आते हैं उनके परिचय हम पाने की इच्छा रखते हैं। कहाँ से आए हैं, क्यों जुड़े हैं, और कैसे लग रहा है इत्यादि हम जानने का इच्छा रखते हैं। कथम चर्चायां भावः अस्ति, सुनकर कैसे लगता है, और कोई आपकी इच्छा है तो बता सकते हैं। एवं परिवर्तनं किमपि इच्छन्ति चेत्। अस्तु वा? आम्। हम्म, अस्तु, म्यूट् अस्ति। नमो नमः नीलम। बहु सम्यक् कथायां मह्यं तु बहु रोचते। निशाद् जी वदन्तु। अस्तु, अधुना भवन्तः सम्यक् कक्षा इति केवलं केवलम् एतत् वचनं शृण्वन्ति। यदा पुरतः आगच्छन्ति मम दोषाः ज्ञायन्ते भवद्भ्यः। तथा दोषाः बहवः भवन्ति। यथाशक्ति चिन्तनं भवतु इति चर्चां कुर्मः। श्वः प्रातः 8 वादने आरम्भं कुर्मः। अस्तु वा? आमाम्। अस्तु। धन्यवादः। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।